अर्थकदलीच्यूतपनसेक्षुकमोदकं बालसूर्यनिभं वन्दे देवं बालगणाधिपम्। पाशाङ्कुशापूपकपित्थजम्बूस्वदन्तशालीक्षुमपि स्वहस्तैः धत्ते सदा यस्तरुणारुणाभः पायात् स युष्मांस्तरुणो गणेशः। नारिकेलाम्रकदलीगुडपायसधारिणं शरच्चन्द्राभवपुषं भजे भक्तगणाधिपम्। वेतालशक्तिशरकार्मुकचक्रखड्गखट्वाङ्गमुद्गरगदाङ्कुशनागपाशान् शूलं च कुन्तपरशुं ध्वजमुद्वहन्तं वीरं गणेशमरुणं सततं स्मरामि। आलिङ्ग्य देवीं हरिताङ्गयष्टिं परस्पराश्लिष्टकटिप्रदेशं सन्ध्यारुणं पाशसृणीवहन्तं भयापहं शक्तिगणेशमीडे। यं पुस्तकाक्षगुणदण्डकमण्डलु श्रीविद्योतमानकरभूषणमिन्दुवर्णं स्तम्भेरमाननचतुष्टयशोभमानं त्वां यः स्मरेत् द्विजगणाधिपते स धन्यः। पक्वचूतफलपुष्पमञ्जरीरिक्षुदण्डतिलमोदकैः सह उद्वहन् परशुमस्तु ते नमः श्रीसमृद्धियुत हेमपिङ्गळा। नीलाब्जदाडिमी वीणाशाली गुञ्जाक्षसूत्रकं दधदुच्चिष्टनामायं गणेशः पातु मेचकः। शङ्खेक्षु चापकुसुमेषु कुठारपाशचक्रस्वदन्तसृणिमञ्जरिकाशराद्यैः पाणिश्रितैः परिसमीहितभूषणश्रीविघ्नेश्वरो विजयते तपनीयगौरः। दन्तकल्पलतापाशरत्नकुम्भाङ्कुशोज्ज्वलं बन्धूककमनीयाभं ध्यायेत् क्षिप्रगणाधिपम्। अभयवरदहस्तः पाशदन्ताक्षमाला सृणिपरशु दधानो मुद्गरं मोदकं च फलमधिगतसिंहः पञ्चमातं गवत्रो गणपतिरतिगौरः पातु हेरम्बनामा। बिभ्राणः शुकबीजपूरकमिलन्माणिक्यकुम्भाकुशान् पाशं कल्पलतां च खड्गविलसज्ज्योतिः सुधानिर्झरः श्यामेनात्तसरोरुहेण सहितं देवीद्वयं चान्तिके गौराङ्गो वरदानहस्तसहितो लक्ष्मीगणेशोऽवतात्। हस्तीन्द्राननमिन्दुचूडमरुणच्छायं त्रिनेत्रं रसादाश्लिष्टं प्रियया सपद्मकरया स्वाङ्कस्थया सन्ततम् बीजापूरगदेक्षुकार्मुकलसच्चक्राब्जपाशोत्पलव्रीह्यग्रस्वविशानरत्नकलशान् हस्तैर्वहन्तं भजे। पाशाङ्कुशपूपकपित्थजम्बूस्वदन्तशालीक्षुमपि
पाशाङ्कुशस्वदन्ताम्रफलवानाकुवाहनः विघ्नं निहन्तु नः सर्वं रक्तवर्णो विनायकः। पाशाङ्कुशापूपकुठारदन्तचञ्चत्कराक्लुप्तवराङ्गुलीकं पीतप्रभं कल्पतरोरधस्थं भजामि नृत्तोपपदं गणेशम्। कल्हारशालिकमलेक्षुकचापबाणदन्तः प्ररोहकगदी कनकोज्ज्वलाङ्गः आलिङ्गनोद्यतकरो हरिताङ्गयष्ट्या देव्या करोतु शुभमूर्ध्वगणाधिपो मे। रक्तो रक्ताङ्गरागाङ्कुशकुसुमयुतस्तुन्दिलश्चन्द्रमौलिः नेत्रैर्युक्तस्त्रिभिर्वामनकरचरणो बीजपूरं दधानः हस्ताग्राक्लुप्तपाशाङ्कुशरदवरदो नागवक्त्रो हि भूषो देवः पद्मासनस्थो भवतु सुखकरो भूतये विघ्नराजः। सिन्दूराभमिभाननं त्रिनयनं हस्ते च पाशाङ्कुशौ बिभ्राणं मधुमत्कपालमनिशं साध्विन्दुमौलिं भजे। पुष्ट्याश्लिष्टतनुं ध्वजाग्रकरया पद्मोल्लसद्धस्तया तद्योन्याहितपाणिमात्तवसुमत्पात्रोल्लसत्पुष्करम्। गजेन्द्रवदनं साक्षाच्चलत्कर्णसुचामरम् हेमवर्णं चतुर्बाहुं पाशाङ्कुशधरं वरम् स्वदन्तं दक्षिणे हस्ते सव्ये त्वाम्रफलं तथा पुष्करैर्मोदकं चैव धारयन्तमनुस्मरेत्। धृतपाशाङ्कुशकल्पलता स्वरदश्च बीजपूरयुतः शशिशकलकलितमौलिस्त्रिलोचनोरुणश्च गजवदनः भासुरभूषणदीप्तो बृहदुदरः पद्मविष्टरोल्लसितः विघ्नपयोधरपवनः करधृतकमलः सदास्तु मे भूत्यै। हरिद्राभं चतुर्बाहुं करीन्द्रवदनं प्रभुं पाशाङ्कुशधरं देवं मोदकं दन्तमेव च भक्ताभयप्रदातारं वन्दे विघ्नविनाशनम्। लम्बोदरं श्यामतनुं गणेशं कुठारमक्षस्रजमूर्ध्वगात्रं सलड्डुकं दन्तमधः कराभ्यां वामेतराभ्यां च दधानमीडे। पाशाङ्कुशस्वदन्ताम्रफलवानाखुवाहनः विघ्नं निहन्तु नः शोणः सृष्टिदक्षो विनायकः। कल्हाराम्बुजबीजपूरकगदा दन्तेक्षु चापं सुमुं बिभ्राणो मणिकुम्भशालिकलशौ पाशं सृणिं चाब्जकं गौराङ्ग्या रुचिरारविन्दकरया देव्या समालिङ्गितः शोणाङ्गः शुभमातनोतु भजताम् उद्दण्डविघ्नेश्वरः। पाशाङ्कुशौ दन्तजम्बुदधानः स्फाटिकप्रभः रक्तांशुको गणपतिर्मुदे स्यादृणमोचकः।
वृक्षमालां कुठारं च रत्नपात्रं स्वदन्तकं धत्ते करैर्विघ्नराजो डुण्ढिना मामुदेस्तु नः। स्वदन्तपाशाङ्कुशरत्नपात्रं करैर्दधानो हरिनीलगात्रः रक्तांशुको रत्नकिरीटमाली भूत्यै सदा मे द्विमुखो गणेशः। श्रीमत्तीक्ष्णशिखाङ्कुशाक्षवरदान् दक्षे दधानः करैः पाशं चामृतपूर्णकुम्भमभयं वामे दधानो मुदा पीठे स्वर्णमयारविन्दविलसत्सत्कर्णिकाभासुरे स्वासीनस्त्रिमुखः पलाशरुचिरो नागाननः पातु नः। वीणां कल्पलतामरिं च वरदं दक्षे विदत्ते करैर्वामे तामरसञ्चरत्नकलशं सन्मञ्जरीं चाभयम् शुण्डादण्डलसन्मृगेन्द्रवदनः शङ्खेन्दुगौरः शुभो दिव्यद्रत्ननिभांशुको गणपतिः पायादपायत्सनः। योगारूढो योगपट्टाभिरामो बालार्काभश्चेन्द्रनीलांशुकाढ्यः पाशे क्ष्वक्षान् योगदण्डं दधानो पायान्नित्यं योगविघ्नेश्वरो नः। तप्तकाञ्चनसङ्काशश्चाष्टहस्तो महत्तनुः दीप्ताङ्कुशं शरं चाक्षं दन्तु दक्षे वहन् करैः वामे पाशं कार्मुकं चलतां जम्बुदहत्करैः रक्तांशुकः सदा भूयात् दुर्गा गणपतिर्मुदे। बालार्कारुणकान्तिर्वामे बालां वहन्नं केलसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां दक्षीं कुशवरदानं वामे पाशं च पायसं पात्रं नीलांशुकलसमानः पीठे पद्मारुणे तिष्ठन् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्।